मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपा तमहं वन्दे परमानन्दम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। मंचासीनाः विद्वांसः अद्यतन कार्यक्रमस्य मुख्यातिथिरूपेण ये समागताः प्रोफेसर राम किशोर त्रिपाठी महोदयाः, अस्य संकायस्य प्रमुखाः आरव मुदन महोदयाः, अस्मच्चिरपरिचिताः, अस्य विशिष्टाद्वैत विभागस्य अध्यक्षाः प्रोफेसर अनंतन महोदयाः, अस्य विभागस्य आचार्याः प्रोफेसर सुदर्शन महोदयाः, अन्येपि अत्र अस्माकं पूर्वपरिचिताः सुहृदः अत्र विलसन्त्य विद्यापीठस्य वयं विद्यापीठमेव वदामः। इदानीमपि सैव अभ्यासः जातः लालबहादुर शास्त्री विद्यापीठमित्येव। राष्ट्रीय संस्कृत विश्वविद्यालयस्य आचार्याः महापात्र महोदयाः, झा महोदयाः, कौशलेन्द्र राजस्थाने विश्वविद्यालयस्य कुलपति महोदयाः, पाठक महोदयाः ते कार्यव्यस्ताः इति मन्ये। सर्वेभ्यः छात्रेभ्यः प्रणतितदयः। अस्माकमेव छात्रः अत्र आचार्यः विजय गुप्ता महोदयः दूरदर्शने अस्ति अत्र। सर्वेभ्यः नमस्कारः। अद्य भारतीय परंपरायां विशिष्टाद्वैत वेदान्तस्य स्थानं योगदानम् इत्यस्मिन् विषये या एकदिवसव्यापिनी संगोष्ठी प्रवृत्ता उद्घाटनसत्रमिदम्। अहं भाग्यनगरे वेदान्तवर्धिनी विद्यालये पठितवान्। अहमपि वैष्णव एव जन्मना। मम गुरवः सर्वेपि प्रसिद्ध वैष्णवाः, प्रतिवादी भयंकर अन्नंगराचार्य महोदयाः, अत्यंत विद्वत् तल्लजाः समुद्राल श्रीनिवासाचार्य महोदयाः, अमरवादी कृष्णमाचार्य महोदयाः, वंगीपुरम रामानुजाचार्य महोदयाः, एते सर्वे इतोपि सन्ति। एते सर्वेपि आचार्याः अस्मान् पाठितवन्तः। महाविद्यालये उत्तर भारतीय महाविद्यालयः इति वदन्ति, वयं कलाशाला इति वदामः तत्र। ते सर्वे अस्माकं गुरवः आसन्। मरिलट्टि श्रीरङ्गाचार्य महोदयाः ते चिरंजीवी स्वामी महोदयानां गुरवः आसन्। अर्थात् ते न्यायशास्त्रं गुरवः इत्युक्ते सम्प्रदाय गुरवः न, न्यायशास्त्रं पाठितवन्तः। ते तु न्यायशास्त्रे मूर्धन्याः। अहं तु वदामि न्यायशास्त्रे व्याघ्रतुल्याः। तादृश विद्वांसः एतावत्पर्यन्तं तादृशान् न दृष्टवान्। तेषां स्वरः एव गम्भीरः आसीत्। अहं किमर्थं वदामि एतत् सर्वम् इत्युक्ते तेषां गुरूणां प्रसादेन एव अस्माभिः विद्या समुपार्जिता। तत्र विशिष्टरूपेण अहं सर्वदा एतेषु दर्शनेषु कदा कदाचित् विचारं करोमि। अस्माकं हिन्दू धर्मे यद्यपि एतानि दर्शनानि सर्वाणि सन्ति, इदानीम् एते मोक्षविषये उक्तवन्तः। सम्प्रति कः मोक्षविषये चिन्तयति? शास्त्रार्थमेव वयं पठामः मोक्षः मोक्षः मोक्षः। मोक्षं कोऽपि न चिन्तयति, न इच्छति च। अद्यत्वे महान् क्लेशः समागतः। विशिष्टाद्वैत सिद्धान्तः एव अत्यन्त समादृतः, व्यवहारेपि अस्ति वस्तुतः। यद्यपि अद्वैत वेदान्तस्य विषयाः तत्र विचित्रं जातम्। अस्माकं संस्कृतक्षेत्रे पाठ्यसत्रेषु पाठ्यप्रणालीषु विश्वविद्यालयेषु अद्वैत वेदान्त एव प्रसिद्धः, अत्यन्तं प्रसिद्धः, सर्वत्र प्रचलति। परन्तु व्यवहारे समाजे विशिष्टाद्वैतस्य एव विजयः भवति। द्वैतस्य विशिष्टाद्वैतस्य विजयः भवति। तस्यैव आचरणं हिन्दुसमाजः अद्य करोति। बहूनि तत्र उदाहरणानि सन्ति। वयं सर्वेपि विष्णोः भगवतः सर्वदा वयं पूजां कुर्मः। विशिष्टाद्वैतसिद्धान्तः सैवतमेव विषये कथयति। भक्त्या एव ईश्वरः गम्यः। जीवेश्वरौ पृथग्भूतौ
ब्रह्मणा व्यापृतं जगति तत्र पूर्णप्रज्ञेनापि पुनः पुनः निर्दिष्टं जीवेश्वरौ पृथग्भूतौ इति उक्तम्। इदानीं पश्यन्तु छात्राः भवन्तः सिद्धान्ताः बहवः सन्ति। इदानीम् अहं तदर्थमेव प्रथमम् उक्तवान् वयं व्यवहारे किं कुर्मः इति। तदर्थं सिद्धान्तान् सिद्धान्तरूपेण वयं पठामः। यतोहि अस्माकम् आचार्याः पूर्वम् अस्माकं प्राचीनभारते या स्थितिरासीत् सर्वेपि मोक्षविषये चिन्तनं कुर्वन्ति स्म। यतोहि इव बुद्धदर्शनेपि भगवता बुद्धिना यद्यपि बहवः विषयाः उक्ताः परन्तु सर्वे विषयाः निर्वाणार्थमेव उक्ताः। तत्र यद्यपि तत्र षट् पारमिताः सन्ति परन्तु प्रज्ञा एव अत्यन्त प्रधाना प्रमुखा पारमिता अस्ति। तदर्थमेव शान्तिः इमं परिकरं सर्वं प्रज्ञार्थं हि मुनिर्जगौ इति कथयति। मुनिः इति कथयति। मुनिः इत्युक्ते बुद्धः एव। एवं प्रकारेण अस्माकं प्राचीनभारते भिन्नमेव वातावरणम् आसीत्। सर्वेपि मोक्षविषये चिन्तनं कुर्वन्ति स्म। अस्याः सृष्टेः कारणं किमिति चिन्तनं कुर्वन्ति स्म। अद्यत्वे अस्माकं शास्त्रान् केवलं पठनार्थमेव कक्षाकृतेव वयं एतादृशचिन्तनमेव न कुर्मः। सा विद्या या विमुक्तये इति यत् लक्ष्यमासीत् अद्यत्वे तद् न दृश्यते। तदर्थं रामानुजाचार्याणां बहु योगदानमस्ति। बहु पूर्वं मया रामानुजाचार्याणां विषये किञ्चित् लिखितम् इति अद्य अहं श्रावयामि। द्राविडेषु जनं लब्ध्वा बाल्यादेव कृतश्रमः विष्णुतत्त्वं विशुद्धं यो लोके स्थापितवान् गुरु स च रामानुजश्रेष्ठः तत्त्वं सात्विकमुत्तमं लोके प्रवर्तयामास श्रेष्ठमानन्दवर्धकम् मोक्षप्रदायकं मन्त्रं श्रुत्वाचार्य प्रबोधितं लभन्तां मुक्तिपदवीं जनाः सर्वेऽपि भारते यथाधिकारः सुदृढः ब्राह्मणानां भवेदिह जनानाम् अन्यवर्णानां तथा मोक्षे भवेत् सदा। चिन्तयन्ति तम् आचार्यः रामानुजाचार्याः चिन्तितवन्तः सर्वेषां मोक्षे अधिकारः भवेत् इति मन्त्रं श्रुत्वा मन्दिरस्य उपरि गत्वा सर्वेभ्यः श्रावितवन्तः रामानुजाचार्याः। एतत् विषयम् अद्यत्वे विश्वविद्यालयेषु या नियमान् एते UGC इत्यादयः ये नियमान् कल्पयन्ति तैः सर्वैरपि पठनीयं। रामानुजाचार्याः कीदृशाः, पूर्णप्रज्ञाः कीदृशाः। पेजावरस्वामी महोदयाः तत्र सर्वत्र गतवन्तः। तत्र दलितानामपि ग्रामेषु गत्वा ते प्रचारं कृतवन्तः। तथाविधाः आचार्याः अत्र सन्ति इति सर्वैरपि ज्ञातव्यमस्ति। तदर्थम् एते रामानुजाचार्याः एवं कृतवन्तः। महान्तः आचार्याः आसन्। मोहाविद्या समुत्पन्ना बुद्धिः बन्धनकारिणी भक्त्या विशुद्धया मुक्तिः साध्या भवति भूतले। विषयान् ईदृशान् सर्वान् उक्त्वा मोक्षप्रदायकान् लोके प्रवर्तयामास तत्त्वं रामानुजो गुरुः। वेदान्तसारः इति रामानुजदर्शनेपि अस्ति। रामानुजाचार्येणैव प्रेरितं वेदान्तसारः इति। परन्तु जनाः बहवः वेदान्तसारः इत्युक्ते एकमेव वेदान्तसारं जानन्ति। सिद्धान्तस्य ते जानन्ति। अन्येपि बहवः ग्रन्थाः सन्ति। अस्माकं संस्कृतसाहित्ये किं जातं प्रभूतानि शास्त्राणि प्रभूतं साहित्यं संस्कृतज्ञाः एव न जानन्ति। अन्ये कथं जानन्ति? उदाहरणार्थं द्वैतसिद्धान्ते केवलं पूर्णप्रज्ञेन 38 ग्रन्थाः रचिताः। 38 ग्रन्थाः रचिताः आचार्य मध्वाचार्येण पूर्णप्रज्ञा इति तेषाम् अपरं नाम। रामानुजाचार्यैः अस्मिन् सम्प्रदाये बहवः ग्रन्थाः अत्यन्तप्रसिद्धः ग्रन्थः एष एव वेदान्तसारः इति। तादृशग्रन्थाः बहवः सन्ति। परन्तु यदि संस्कृतज्ञाः एव तान् सर्वान् ग्रन्थान् न जानन्ति तर्हि संस्कृतसाहित्यस्य हानिरेव भवति। तदर्थम् अहम् एवं चिन्तयामि। विशिष्टाद्वैतसिद्धान्तविभागः यः अस्ति राष्ट्रीय संस्कृतविश्वविद्यालये एषः विश्वविद्यालयः एतादृशान् कार्यक्रमान् पुनः पुनः कुर्यात्। अत्र विद्यमानाः ये आचार्याः सन्ति आरवं महोदयाः अनन्तरं महोदयाः सुदर्शन महोदयाः अन्येपि सर्वेपि आचार्याः अस्मिन् सिद्धान्ते के के विशिष्टाः तत्र सिद्धान्ताः सन्ति इति सर्वैः जनैः ज्ञातव्यम्। तेन अत्यन्त
आनन्ददायकं भवति। यतोहि पश्यन्तु अस्माकं बाल्यकाले वयं सर्वदा प्रतिदिनमपि पठन्तः आस्म मुकुन्दमालास्तोत्रं। तत्र ह्यः एव कक्षायाम् अहम् एतं श्लोकम् उक्तवान्। अहं पाठयन्नासं बोधिचर्यावतारं, परन्तु विषयः स एव भवति सर्वत्र। तत्रापि शान्तिदेवः तमेव विषयं वदति, अत्रापि कुलशेखराழ்वार् मुकुन्दमालायां तमेव विषयं वदति। जीवने वयं यत्किञ्चिदपि कार्यं कुर्मः, अन्तिमसमये भगवतः नामस्मरणं कुर्मः चेत् मोक्षः भवति इति। यतोहि भगवद्गीतायां श्लोकः अस्ति किल, अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति त्यजति देहं स याति परमां गतिम् इति उक्तवान् किल। तर्हि सर्वे चिन्तयन्ति, परन्तु अन्त्यकाले कथं वयं हरिनामस्मरणं कुर्मः, नारायणस्य नामं कुर्मः। तत्र भगवद्गीतायां यः श्लोकः अस्ति तत्र किमुक्तं, सर्वदा सम्यक् पठनीयमस्ति। अन्तकाले च इति उक्तवन्तः। अन्तकाले च इति उक्तम्। अन्तकाले एव न, अन्तकाले चेत् अन्तिमकाले स एव स्मर्तुं शक्नोति यः सम्पूर्णजीवने स्मर्तुं शक्नोति, स एव अन्तकाले च भवति। तदर्थं स एव विषयः अस्माकं विशिष्टवेदान्ते अस्ति। सर्वदा नारायणस्य स्मरणं कर्तव्यम्। एवमेव भवति। Practical Vedanta should be practical. It should not be only in the books. So Vishishtadvaita teaches practical Vedanta. That's what I was telling. The Hindu Dharma, Vishishtadvaita is actually being performed. Tadartham asmabhi iti sarve vishyaः ज्ञातव्याः। कृष्णत्वदीय पद पंकज पंजरान्तः अद्यैव मे विशतु मानस राजहंसः। तथापि अत्यंत आलंकारिकरूपेण कृष्णत्वदीय पद पंकज पंजरान्तः अद्यैव विशतु मे मानस राजहंसः। प्राण प्रयाण समये कफवात विद्धैः कंठावरोधन विधौ स्मरणं कुतस्ते। प्राण प्रयाण समये भगवतः स्मरणमेव कदाचित् न भवति इति मन्ये। अस्माभिः सर्वैरपि गभीरतया चिन्तनीयम्। जीवनं क्षणिकं भवति, दुर्बलप्रायं भवति। अस्माकं जीवनं शाश्वतं नास्ति। एतानि पदानि शाश्वतानि न सन्ति। नारायणस्य स्मरणं सर्वदा करणीयं भवति। यतोहि नारायणस्य स्मरणम् इदानीं न कुर्मः चेत् न जाने वयम् अन्तिमसमये किं भविष्यति। तादृश विशिष्टान् विषयान् सिद्धान्तान् प्रतिपादयति विशिष्टाद्वैतसिद्धान्तः। अस्य कार्यक्रमस्य संरचनार्थं तदर्थम् अहं भूयः सर्वेभ्यः आचार्येभ्यः धन्यवादाः।